श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। पूर्वस्मिन् पाठे अस्माभिः अनुकूलनायकपर्यन्तं दृष्टम्। इदानीं शठनायकस्य लक्षणं किमिति पश्यामः। शठोऽयमेकत्र बद्धभावो यः दर्शित बहिरनुरागः विप्रियमन्यत्र गूढमाचरति। अयं शठः यः एकत्र बद्धभावः दर्शित बहिरनुरागः अन्यत्र गूढं विप्रियम् आचरति। एतदेव वृत्तौ एवं विवृणोति। यः पुनः एकस्यामेव नायिकायां बद्धभावः द्वयोरपि नायिकयोः बहिर्दर्शित अनुरागः अन्यस्यां नायिकायां गूढं विप्रियमाचरति, सः शठः। यः पुनः एकस्यामेव नायिकायां पत्नीद्वयं यदि स्तः तदा एकस्यां नायिकायाम् अनुरागवान् भवति, बद्धभावः, कृतानुरागः। किन्तु द्वयोः अपि नायिकयोः बहिः दर्शितानुरागः, द्वयोः अपि नायिकयोः स्नेहं प्रकटितस्नेहः। किन्तु अन्यस्यां नायिकायां गूढं नाम गुप्तं विप्रियं नाम अहितम् आचरति, सः शठः इति उच्यते। यः द्वयोः नायिकयोः मध्ये एकस्यां बद्धभावः अन्यस्यां तु केवलं बहिः दर्शितानुरागोऽपि गूढं विप्रियमाचरति। केवलं बहिः एव स्नेहं दर्शयति एकस्याः कृते, परन्तु अन्ततः तस्य स्नेहः न भवति तस्याम् इति तात्पर्यमत्र। सः शठनायकः भवति। तत्र उदाहरणं शठान्यस्याः काञ्ची मणिरणितमाकर्ण्य सहसा यदाश्लिष्यन्नेव प्रशिथिलभुजग्रन्थिरभवः तदेतत् क्वाचक्षे धृतमधुमयत्वद् बहुवचो विषेणाघूर्णन्ति किमपि न सखी मे गणयति। हे शठ नाम हे धूर्त, आश्लिष्यन् एव आलिङ्गन् एव, सहसा नाम झटिति अतर्कित एव अनिरीक्षिततया, अन्यस्याः नाम अपरस्याः काञ्चीमणिरणितं नाम रशनायाः झङ्कारं शब्दं, तादृशं शब्दम् आकर्ण्य श्रुत्वा प्रशिथिल भुजग्रन्थिः तत्क्षणमेव तस्य आलिङ्गनं किञ्चित् शिथिलं कृतवान्, श्लथ बाहुवेष्टनः। यत् अभवः त्वम् अभूः तत् नाम एतत् त्वदीयं चरितं क्व आचक्षे, एतादृशं भवतः चरित्रं कुत्र अहं कथयामि। धृत मधुमयत्वद् बहुवचो मिषेण, धृतमधुमयम् इत्युक्ते समभाग सर्पिः क्षौद्रस्वरूपं, त्वद् बहुवचः भवत् प्रचुरवचनं, यत् मधुमयमासीत् पूर्वं तदेव विषं गरलं तेन आघूर्णन्ति विमुह्यन्ति सति मे सखी नाम वयस्या किमपि नाम मदुक्तं त्वद्रहस्यम् इति न गणयत् न विचारयत्। अत्र एकत्र नायिकायां बद्धभावत्वेन अन्यस्याम् आलिङ्गनमार्गेण बहिः अनुरागं प्रदर्श्य विप्रियाचरणात्
नायकस्य शठत्वम् इति उच्यते। एतादृशः शठनायकः भवति। येषां च त्रैविध्यादुत्तममध्यमाधमत्वेन उक्ता नायकभेदाश्चत्वारिंशत् तथाष्टौ च। येषां च उत्तममध्यम अधमत्वेन त्रैविध्यात् चत्वारिंशत् तथा अष्टौ नायकभेदाः उक्ताः। येषां नाम उक्त षोडशभेदानाम् उत्तम मध्यम अधमत्वेन नाम उत्तमादिरूपेण उत्तम मध्यम अधम एवं रीत्या त्रैविध्यात् त्रिविधत्वात् चत्वारिंशत् तथा अष्टौ नायकभेदाः नायकप्रकाराः उक्ताः। येषाम् उक्तषोडशभेदानाम् इति वृत्तौ विवृणोति। प्रथमतः चतुर्विधाः नायकाः भवन्ति। तेषां च प्रत्येकं चतुर्भेदेन षोडश, तेषां च प्रत्येकं भेदत्रयेण अष्टाचत्वारिंशत् नायकभेदाः भवन्ति इति संख्या अत्र दत्ता वर्तते। अथ प्रसङ्गादेतेषां सहायान् आह। एतदनन्तरं नाम प्रसङ्गप्राप्तेः एतेषां नाम नायकानां सहायाः नाम कार्यसाधकाः। नायकस्य कार्यसाधने ये साहाय्यमाचरन्ति ते सहायाः इति उच्यन्ते। तेषां विषये आह। दूरानुवर्तिनी स्यात् तस्य प्रासङ्गिकेति वृत्ते तु किञ्चित् तद्गुणहीनः सहाय एवास्य पीठमर्दाख्यः। तस्य दूरानुवर्तिनी प्रासङ्गिके इति वृत्ते तु अस्य किञ्चित् तद्गुणहीनः सहायः एव पीठमर्दाख्यः स्यात् इति अन्वयः कारिकायां। तस्य नाम नायकस्य दूरानुवर्तिते नाम दूरम् अनुवर्तते इति दूरपर्यन्तस्थायिनी प्रासङ्गिकेति वृत्ते प्रसङ्गवशात् उत्थापिते चरित्रे किञ्चित् तद्गुणहीन तादृशवस्तुनि किञ्चित् तद्गुणहीनः तद्गुण नाम नायकगुणाः तस्य नाम नायकस्य गुणैः नाम त्यागित्वम् इत्यादिगुणैः किञ्चित् ऊनः किञ्चिदेव न्यूनः स्यात् सः पीठमर्दाख्यः भवति। तस्य नायकस्य बहुव्यापिनी प्रसङ्गसङ्गते इति वृत्ते अनन्तरोक्तैः नायकसामान्यगुणैः किञ्चिदूनः पीठमर्दनाम सहायो भवति। रामचन्द्रादीनां सुग्रीवादयः एतादृशाः सहायाः भवन्ति। बहुव्यापिनी प्रसङ्गसङ्गते नाम रामायणस्य कथावस्तु वयं सर्वे जानीमः। तत्र सुग्रीवस्य तु प्रासङ्गिकरूपेण नाम सीताम् आदाय यदा रावणः गतवान् तदा सीतया वियुक्तः रामः ताम् अन्विष्यन् सर्वत्र अटति। तदा प्रसङ्गात् सुग्रीवस्य परिचयः तस्य प्राप्तः। सः सुग्रीवः अपि नायकगुणयुक्तः एव वर्तते। तेन रामेण समानः एव भवति, परन्तु किञ्चिदूनः पीठमर्दः इति वक्तुं शक्यते। अथ शृङ्गारसहायाः इति शृङ्गारसहायान् विवृणोति। नाम नायकस्य शृङ्गारे ये सहायाः भवन्ति तेषां निरूपणं क्रियते। शृङ्गारेस्य सहाया विटचेटविदूषकाद्याः स्युः। भक्ता नर्मसु निपुणाः कुपितवधू मानभञ्जनाः शुद्धाः। शृङ्गारे अस्य सहायाः के स्युः? विटचेटविदूषकाद्याः स्युः। अस्य भक्ताः नर्मसु निपुणाः कुपितवधू मानभञ्जनाः शुद्धाः विटचेटविदूषकाद्याः शृङ्गारे सहायाः स्युः। अस्य नायकस्य भक्ताः नाम अनुरक्ताः इत्यर्थः। नर्मसु नाम परिहासादिषु वैयक्तिकविषयेषु अपि निपुणाः ये प्रवीणाः भवन्ति। कुपितवधू मानभञ्जनाः
कुपितानां क्रुद्धानां वधूनां वनितानां मानभञ्जकाः भवन्ति ते मानस्य भञ्जनं कुर्वन्ति मानिनी मानभङ्गदक्षाः भवन्ति एते शुद्धाः भवन्ति किन्तु वञ्चनादिकं तु कापट्यादिकं तु नाचरन्ति शुद्धचरित्राः भवन्ति सच्चरित्राः एते विट चेट विदूषकः इत्याद्याः नाम आदिपदात् अत्र मालाकारः ताम्बूलिकः गान्धिकः इत्यादयः अपि गृह्यन्ते एते नायकस्य शृङ्गाररसे सहायः भवन्ति आदिशब्दात् मालाकार रजक ताम्बूलिक गान्धिकादयः इति वृत्तौ विवृणोति मालाकारः नाम मालिकः रजकः निर्णेजकः यः वस्त्रप्रक्षालनादिकं यत् करोति ताम्बूलिकः नाम ताम्बूलादि निर्माता गान्धिकः सुगन्धिद्रव्यनिष्पादकः भवति तत्रापि आदिशब्दः प्रयुज्यते गान्धिकादयः इति तत्र सुहृदादयः अपि ग्रहीतुं शक्यन्ते अस्य इति यदुक्तं कारिकायां तत्र पुंस्त्वम् अविवक्षितं वस्तुतः यतोहि नायिकायाः अपि एते सहायाः भवन्ति न केवलं नायकस्य तेन मृच्छकटिके वसन्तसेनायाः अपि विटः सहायकः वर्तते विटः मृच्छकटिके सहायः भवति तथैव मालतीमाधवे चेटः सहायः भवति अभिज्ञानशाकुन्तले तु माढव्यः सहायकः वर्तते तत्र विटः संभोगहीनसम्पत्तु विटस्तु धूर्तः कलैकदेशज्ञः वेशोपचारकुशलः वाग्मी मधुरोऽथ बहुमतो गोष्ठ्याम् संभोगहीनसम्पत् धूर्तः कलैकदेशज्ञः वेशोपचारकुशलः वाग्मी मधुरः अथ गोष्ठ्यां बहुमतः एषः विटः इति एवम् अन्वयः संभोगहीनसम्पत् नाम भोगातिशयेन विनाशिता सम्पत्तिः यस्य अथवा येन सह नाम एषः भोगे एव निरतः इति हेतोः तस्य सर्वाः सम्पत्तयः विनाशिताः सन्ति तादृशः भवति विटः पुनः धूर्तः इत्यस्य द्यूतादि निपुणः द्यूतकृत् कलैकदेशज्ञः नाम कलानां नाम गीत वादित्र नृत्य इत्यादीनाम् एकदेशः नाम एकस्यां कलायां सः निरतः भवति वेशोपचारकुशलः वेशे नाम वेश्यालये उपचारः व्यवहारः तत्र कुशलः प्रवीणः भवति पुनः वेशभूषादिषु अपि कुशलः इत्यपि भवति वाग्मी वाक्पटुः मधुरः मनोहरः न तु दुःस्वभावः अथ एवमेव गोष्ठ्यां सभायां बहुमतः नाम अधिकं सम्मतः एषः विटः इति कथ्यते मृच्छकटिके एतद् द्रष्टुं शक्यते अस्माभिः चेटः तु प्रसिद्ध एव इत्युक्ते भृत्यत्वेन सर्वजनविदितः अतः अस्य लक्षणकरणं नावश्यकमिति मत्वा साहित्यदर्पणकारेण तस्य लक्षणादिकं नोक्तम् कुसुमवसन्ताद्यभिदः कर्मवपुः वेशभाषाद्यैः हास्यकरः कलहरतिः विदूषकः स्यात् स्वकर्मज्ञः विदूषकस्य स्वरूपम् अस्यां कारिकायां वर्णयति कुसुमवसन्ताद्यभिदः कर्मवपुः वेशभाषाद्यैः हास्यकरः कलहरतिः स्वकर्मज्ञः विदूषकः स्यात् कुसुमवसन्ताद्यभिदः कुसुम वसन्त इत्यादि नाम अभिदा इत्युक्ते अत्र नाम इत्यर्थः तस्य भवति विदूषकस्य पुष्पवाचक वसन्तकालवाचक शब्दनाम आदिपदात् अन्यविधनामापि ग्रहीतुं शक्यते
सः कर्मवपुः वेशभाषाद्यै नाम कर्मणा नाम कार्येण वपुषा शरीरचेष्टया वेशेन वसनभूषणविन्यासादिना भाषया च एतादृशैः हास्यकरः भवति, लोकानां कृते हास्यजनकः भवति। अत एव विकृताङ्गवचो वेशैः हास्यकारी विदूषकः इति उक्तमस्ति। तस्य वचः पुनः वेशः भाषा इत्यादि सर्वमपि हास्यकरं भवति। कलहरतिः एष विवादप्रियः, द्वयोर्मध्ये कलहम् उत्पादयति। किन्तु स्वकर्मज्ञः, भोजनादि निजकर्मज्ञः, कस्मिन् समये भोजनं करणीयम् इत्यादि सर्वमपि सदापि स्मरति, कदापि स्वस्य कर्म न विस्मरति। एष नायकसहायः विदूषकः स्यात्। स्वकर्म इत्युक्ते हास्यादि। इदानीम् अभिज्ञानशाकुन्तलेपि वयं पश्यामः, दुष्यन्तः शकुन्तलायाः विषये अत्यन्तं विषण्णः वर्तते, नाम सा लभ्यते वा न वा इति। तदा तदा हास्यमयवचसा तं हासयति माढव्यः, तद् वयं द्रष्टुं शक्नुमः। अर्थचिन्तने सहायम् आह, नायकं प्रति नायकस्य अर्थचिन्तने कः सहायः। इदानीं शृङ्गारे तु एते सहायाः भवन्ति, पुनः अर्थचिन्तने के सहायाः भवन्ति इत्येतत् विवृणोति। मन्त्री स्यात् अर्थानां चिन्तायाम्। अर्थचिन्तनं नाम तन्त्र अवाप इत्यादि। स्वराष्ट्रे क्रियमाणं कर्म तन्त्रमित्युच्यते, परराष्ट्रे तु आवापः इति उच्यते। यद्वा तन्त्रं राजकृत्यः तस्य अवापः नाम योग्य अयोग्य अनुष्ठानं। तेन अत्रापि आदिपदं प्रयुक्तमस्ति, तेन शत्रुविग्रहादयः गृह्यन्ते। एतादृशं सर्वमपि अर्थशब्देन उच्यते। तस्य चिन्तने, तादृश अर्थस्य चिन्तने विचारे सहायं मन्त्री भवति। वृत्तौ विवृणोति अर्थाः तन्त्रावापादयः। तदेव तदा एव उक्तमस्ति, स्वराष्ट्रे कृत्यं तन्त्रं भवति, तदेव परराष्ट्रे आवापः भवति। यत्तु अत्र सहायककथनप्रस्तावे मन्त्री स्वं चोभयं वापि सखा तस्यार्थचिन्तने इति केनचित् लक्षणमुक्तम्। अन्यस्य कस्यापि लक्षणस्य परिचयमत्र ददाति, प्रस्तावं करोति। यत्तु सहायककथनप्रस्तावे नायकस्य सहायककथनप्रकरणे तस्मिन् प्रसङ्गे तस्य अर्थचिन्तने नाम राज्ञः कर्तव्यविचारे मन्त्री एकाकी सः धीसचिवः स्वं राजा च उभयं द्वयं च सखा सहायः भवति। तस्य नायकस्य कर्तव्यपर्यालोचने कर्तव्ये मन्त्री केवलः स्वयं च केवलः, परस्परं मिलित्वा द्वयमपि सहायः इति ज्ञेयम् इति केनचित् अभियुक्तेन। एषः दशरूपककारः धनञ्जयः, तेन उक्तम् एवं यद् लक्षणं कृतं तदपि अर्थचिन्तनोपायलक्षणप्रकरणे एतादृश अस्मिन् सन्दर्भे तत्तु न वक्तव्यमासीत्, किन्तु कार्यविचारस्य ये उपायाः भवन्ति साधनानि, तेषां लक्षणानां प्रस्तावः यत्र वर्तते, विवरणं यत्र वर्तते, तत्र लक्षयितव्यं, तत्र एतद् वक्तव्यमस्ति। परन्तु एतादृशप्रकरणे धनञ्जयेन उक्तम् अयुक्तं मन्यते अयं साहित्यदर्पणकारः। सहायकथनप्रकरणे तत्तु वक्तव्यं नासीत्। नायकस्य
आत्मनः आत्मानं प्रत्येव सहायकत्वं न सम्भवति। अतः सहायत्वस्य भिन्नव्यक्तिनिष्ठत्वात् इदानीं सहायं करोति साहाय्यमाचरति इति कदा उच्यते? मम कृते साहाय्यं करोति इत्युक्ते कश्चन अन्यः साहाय्यं करोति, मम कृते अहमेव सहायः कथं भवामि इति अत्र अभिप्रायः वर्तते। नायकस्य अर्थचिन्तने मन्त्री सहायः इत्युक्तेपि नायकस्य अर्थत एव सिद्धत्वात्, अर्थतः एव सिद्धत्वात्। नाम नेतुः नायकस्य कार्यविचारे मन्त्री धीसचिवः सहायः। अत्र सखी शब्द प्रतिपाद्यं यदस्ति केवलं मन्त्रिणः एव न पुनः आत्मनः इति यदि उच्यते तदा उच्यते यत् नायकस्य अर्थतः तात्पर्यतः एव सिद्धत्वात्, नायकस्य अर्थतः एव सिद्धत्वात् इति अस्ति। तत्र वक्तव्यं किमपि नास्ति, अर्थतः अर्थादेव तत् सिद्ध्यति, तात्पर्यतः एव सिद्ध्यति। स्वं च उभयं च अपि इति अभिधानं व्यर्थं स्यात्। अतः स्वम् इति न वक्तव्यस्य आवश्यकता एव नास्ति। अतः तत् स्वयं सहायत्वं नाम सहभावेन स्वकार्यसाधकत्वं, तच्च स्वयं कार्य अकरणे न सम्भवति, स्वयमपि स्वेनापि कार्यं करणीयमेव, नो चेत् सहभावः न भवति। अतः अर्थचिन्तने मन्त्री सहायः इति मात्र उक्तावपि आत्मनोपि अर्थचिन्तनप्राप्तत्वात् एषः अपि वर्तते इति स्वयमेव ज्ञायते इति हेतोः स्वं च उभयं चापि इति कथनं व्यर्थमेव स्यात्। अन्यद् दूषणं प्रतिपादयति। यदप्युक्तं मन्त्रिणा ललितः शेषाः मन्त्रिष्वायत्तसिद्धयः इति तदपि स्वलक्षणकथनेनैव लक्षितस्य धीरललितस्य मन्त्रिमात्रायत्त अर्थचिन्तनोपपत्तेः गतार्थत्वम्। यदपि उक्तं यत् कथितमस्ति ललितः नाम धीरललितः मन्त्रिणा धीसचिवेन आयत्तसिद्धिः, शेषाः नाम उदात्त उद्धत प्रशान्तः, धीरोदात्त धीरोद्धत धीरोद्धत धीरप्रशान्तः, एते त्रयः मन्त्रिषु आयत्तसिद्धयः। मन्त्रिणा नाम धीसचिवानां स्वेषाम् आत्मनाञ्च आयत्ता सिद्धिः येषां ते तथोक्ताः नाम मन्त्रिष्वायत्तसिद्धयः इति। तदपि स्वलक्षणकथनेन स्वस्य धीरललितस्य लक्षणं तत् कथनेन नाम निश्चिन्तो मृदुरनिशं कलापरो धीरललितः स्यात् इति यदुक्तम् इत्याकारकलक्षणाभिधानेन तेनैव मन्त्रिमात्रायत्त अर्थचिन्तनोपपत्तेः, केवल मन्त्रि अधीन अर्थचिन्तनोपपत्तेः, केवलं मन्त्रिणः अधीने एव वर्तते अर्थचिन्तनम् अस्य ते गतार्थमेव स्वयं ज्ञायते इत्यर्थः। न च अर्थचिन्तने तस्य मन्त्री सहायः नाम कार्यविचारे धीरललितस्य धीसचिवः सहायः, किन्तु स्वयमेव नाम धीसचिवः सहायः न भवति, किन्तु स्वयमेव सहायः भवति। तस्य धीरललितस्य अर्थचिन्तनादि अभावात् अर्थचिन्तनम् इत्यादि सः न करोति। यतोहि धीरललितः इत्युक्ते सदापि सः कलापरः भवति। अतः एतादृश अर्थचिन्तनादिकं तु न करोति, अतः मन्त्री एव तत् करोति। एवं शृङ्गारे पुनः अर्थे चिन्तनं कथं भवति, के सहायाः भवन्ति इति निरूप्य पुनः तस्य नायकस्य अन्तःपुरसहायाः के भवन्ति इत्येतत् विवृणोति। तद्वदवरोधे
वामन षण्ढ किरात म्लेच्छाभीराः शकार कुब्जाद्याः मदमूर्खताभिमानी दुष्कुलतैश्वर्य संयुक्तः सोऽयमनूढा भ्राता राज्ञः श्यालः शकार इत्युक्तः। तर्हि अवरोधे, अवरोधः नाम अन्तःपुरं, तत्र के सहायाः भवन्ति? अन्तःपुरसहायाः नाम नायकस्य रमणीनां पर्यवेक्षणादिकार्यकराः। एतादृशकार्यं के कुर्वन्ति? यतोहि अन्तःपुरे समेषामपि प्रवेशः न भवति। इदानीं यथा अर्थचिन्तनं मन्त्रिणा एव क्रियते, शृङ्गारसहायादिैः विटचेट विदूषकाद्यैः एव क्रियते, परन्तु तैः अन्तःपुरसहायता क्रियते इति नास्ति। यतोहि तत्र सर्वेषामपि प्रवेशः न भवति इति हेतोः तत्र के सहायाः भवन्ति इत्येतदपि स्पष्टतया विवृणोति। तद्वत् अवरोधे वामन षण्ढ किरात म्लेच्छ आभीराः शकार कुब्जाद्याः मदमूर्खताभिमानी दुष्कुलता ऐश्वर्य संयुक्त अनूढा भ्राता सः अयं राज्ञः श्यालः शकार इत्युक्तः। तत्र अवरोधे अन्तःपुरे सहायाः वामन षण्ढ किरात म्लेच्छ आभीराः। वामनः नाम खर्वः, ह्रस्वः भवति, सः उन्नतः न भवति, ह्रस्वशरीरः। षण्ढः नाम नपुंसकः। किरातः, किरात इति कश्चन जातिविशेषः भवति। एते व्याधाः इत्यादयः ये भवन्ति ते किराताः इति उच्यते। वनेचरः इत्यपि वक्तुं शक्यते कदाचित्, कश्चन जातिविशेषः इत्येव भावयामः। म्लेच्छः, म्लेच्छः नाम अनार्यः इति भवति, अनार्यविशेषः। आर्यजनेषु ये संस्काराः भवन्ति ते अस्य न भवन्ति, तेन अनार्यः इति उच्यते। आभीरः नाम गोपालकः। ते शकार कुब्जाद्याः। शकारः नाम राजश्यालः। राजश्यालः इत्युक्ते राज्ञ्याः राजपत्न्याः सहोदरः भवति। राजपत्न्याः सहोदरः भवति। तस्य लक्षणं तु अग्रे वक्ष्यते। अत्र आद्यशब्दात् मूकादयः अपि गृह्यन्ते। षण्ढ वामन किरात कुब्जादयः इत्यस्य उदाहरणं दर्शयति। नष्टं वर्षवरैः मनुष्यगणनाभावादपास्यत्रपाम् अन्तः कञ्चुकि कञ्चुकस्य विशति त्रासादयं वामनः पर्यन्ताश्रयिभिर्निजस्य सदृशं नाम्नः किरातैः कृतं कुब्जा नीचतयैव यान्ति शनकैः आत्मेक्षणा शङ्किनः इति अस्ति। रत्नावल्याम् एतद् वर्तते। इदानीं आद्यशब्दादत्र मूकादयः गृह्यन्ते इति अस्ति। मूकः नाम यः वक्तुं न शक्नोति। आदिपदात् स्वभावतः एव स्त्रीणाम् अनुरागे अनर्हाः, असमर्थाः, अनर्हाः, वृद्धाः, कुरूपी इत्यादयः एतेपि गृह्यन्ते। षण्ढ वामन किरात कुब्जादयः यत्र वर्तन्ते तत्र तस्य एतदुदाहरणं भवति। वानरभयेन अन्तःपुरस्य सम्भ्रान्ततावर्णनपरम् एतत् पद्यं वर्तते। वर्षवरैः नाम षण्ढैः मनुष्यगणनाभावात्, यतोहि मनुष्येषु ते न गण्यन्ते, नपुंसकाः ते मनुष्याः इति न गण्यन्ते, स्त्रियः अपि न पुरुषाः अपि न इत्येवं रीत्या गणनायाः अभावात् न गण्यन्ते इति हेतोः। त्रपां विहाय, त्रपा नाम लज्जा, मनुष्याणां सामान्यतः लज्जा भवति।
विशेषतः पुरुषाणां बाहुल्यं यत्र अस्ति तत्र गन्तुं स्त्रियः लज्जाम् अनुभवन्ति, स्त्रीणां बाहुल्ये सति पुरुषाः तत्र गन्तुं लज्जाम् अनुभवन्ति। परन्तु एते तेभ्यः भिन्नाः नपुंसकाः ये भवन्ति लज्जा न भवति तेषां। तेन लज्जां त्यक्त्वा नष्टम् अन्तर्हितम् अयं वामनः। वामनः नाम खर्वः। त्रासात् भयात् कञ्चुकी कञ्चुकस्य नाम कञ्चुकी यः भवति तस्य कञ्चुकं अन्तःपुरचरवृद्धब्राह्मणस्य। एवं त्रासात् भयात् कञ्चुकी कञ्चुकस्य कञ्चुकिनः अन्तःपुरचरवृद्धब्राह्मणस्य। कञ्चुकस्य नाम बृहत् गात्रावरणस्य। अन्तः नाम आभ्यन्तरं विशति प्रविशति। पर्यन्ताश्रयिभिः बहिर्नगराश्रयशीलैः किरातैः निजस्य नाम्नः सदृशं कृतम्। नाम एतैः किराताः ये भवन्ति, किरम् अतन्ति ये इति किराताः नाम प्रान्तदेशगामिनः, तेषां स्वभावः एव तथा। यदि अपायः कोऽपि आगच्छति तर्हि प्रान्तदेशं प्रति गत्वा ते रक्षणं प्राप्नुवन्ति। तेन तादृश प्रान्तदेशाश्रयणं तेन कृतम्। आत्मेक्षणाशङ्किनः आत्मनः ईक्षणं नाम अवलोकनं तदाशङ्कते, केऽपि अस्मान् पश्येयुः इति आशङ्कन्ते। कुब्जाः नाम गडुलाः नीचतया खर्वत्वेन शनकैः नाम शनैः शनैः मन्दं मन्दं यान्ति व्रजन्ति इति अस्य श्लोकस्य भावार्थः भवति। शकारः मृच्छकटिकादिषु प्रसिद्धः, अन्येपि यथादर्शनं ज्ञातव्याः इति तत् प्रकरणम् उपसंहरति। मृच्छकटिकादिषु प्रसिद्धः राजश्यालः, इतरेपि यथादर्शनं ज्ञातव्याः। अग्रे नायकस्य दण्डसहायाः के भवन्ति इत्येतत् विवृणोति। दण्डे सुहृत् कुमाराटविकाः सामन्तसैनिकाद्याश्च। दण्डे सुहृत् कुमार आटविक सामन्तसैनिकाद्याः। दण्डः नाम दुष्टनिग्रहरूपं कर्म। तस्मिन् कर्मणि सहायाः के भवन्ति? सुहृत् नाम मित्रं, कुमारः नाम पुत्रः, नायकस्य पुत्रः, आटविकः वनदुर्गपालः। ते सामन्तसैनिकाद्याः। सामन्तः नाम मण्डलेश्वरः, सैनिकाद्याः नाम सैन्यप्रभृतयः भवन्ति। एवं दण्डे सहायाः भवन्ति। तदनन्तरं धर्मसहायाः। धर्मे के सहायाः भवन्ति? ऋत्विक् पुरोधसः स्युः, ब्रह्मविदः तापसाः तथा धर्मे। धर्मे नाम धार्मिककृत्येषु ऋत्विक् पुरोधसः याजक पुरोहिताद्याः, ब्रह्मविदः नाम वेदविदः, तथैव तापसाः तपोधनाः स्युः। वृत्तं विवृणोति। ब्रह्मविदो वेदविदः आत्मविदो। आत्मविदः नाम ब्रह्मज्ञानी इत्यर्थः, आत्मज्ञानी। अत एव ब्रह्मजानाति इति ब्राह्मणः इति व्युत्पत्तिं वदन्ति ब्राह्मणशब्दस्य। तादृशाः धर्मे सहायाः भवन्ति नायकस्य। एवम् उत्तमाः पीठमर्धाद्याः इत्युक्ते तत्र सहायाः एतादृशाः भवन्ति। शृङ्गारे सहायाः, अर्थे सहायाः, धर्मे सहायाः, दण्डे सहायाः। एवं तेषु उत्तमाः के इति प्रश्ने कृते सति उत्तमाः भवन्ति पीठमर्दाद्याः। पीठमर्दप्रभृतयः नाम पीठमर्द, मन्त्री, पुरोहित इत्यादयः उत्तमाः नाम उत्तमप्रकृतिकाः भवन्ति। स्वभावेनापि उत्तमाः भवन्ति, संस्कारेणापि उत्तमाः भवन्ति, सुसंस्कृताः भवन्ति इति अत्र तात्पर्यम्।
पीठमर्दाद्याः इत्यत्र आद्यशब्दात् मन्त्रिपुरोहितादयः गृह्यन्ते इति वृत्तौ स्पष्टीकृतवान्। तर्हि मध्यमाः के? मध्यं विटविदूषकौ तथा शकारचेटाद्याः अधमाः परिकीर्तिताः। विटविदूषकौ मध्यौ भवतः इत्युक्ते शकार चेट इत्याद्याः अधमाः इति उक्ताः। विटविदूषकौ तु मध्यौ मध्यमप्रकृतिकौ, उत्तमाः अपि न अधमाः अपि न। कानिचन लक्षणानि उत्तमानामपि भवन्ति, कानिचन अधमलक्षणानि अपि भवन्ति। शकारचेटाद्याः, शकार चेट ताम्बूलिक गान्धिक इत्यादयः अधमाः, एते अधमप्रकृतिकाः भवन्ति। आद्यशब्दात् ताम्बूलिक गान्धिकादयः इति वृत्तौ। अथ प्रसंगात् दूतानां विभागगर्भलक्षणमाह। दूतानां विभागगर्भं लक्षणं प्रतिपादयितुम् उपक्रमते। इदानीं निसृष्टार्थो मितार्थश्च तथा सन्देशहारकः कार्यप्रेष्यस्त्रिधा दूतः दूत्यश्चापि तथाविधाः। कार्ये प्रेष्यः कार्यप्रेष्यः सः दूतः इत्युच्यते। यत्किमपि कार्यमस्ति चेत् तदर्थं यः प्रेष्यते, सन्देशं प्रापयितुं वा यत्किमपि। इदानीं यथा रावणं प्रति रामस्य सन्देशं हनुमान् नीतवान् आसीत्, तथैव कार्यप्रेष्यत्वं तु दूतत्वम् इति दूतलक्षणमस्ति। स च त्रिधा भवति: निसृष्टार्थः, मितार्थः, सन्देशहारकः इति। एवं दूत्यश्चापि तथाविधाः इत्युक्तम्। दूत्यः अपि एताः एव, त्रिविधाः एव, नाम निसृष्टार्थाः, मितार्थाः, सन्देशहारिकाः इति। तत्र कार्यप्रेष्यः दूतः इति लक्षणम्। उभयोः भावमुन्नीय स्वयं वदति चोत्तरम्। सुश्लिष्टं कुरुते कार्यं, निसृष्टार्थस्तु सस्मृतः। निसृष्टार्थः दूतः इत्युक्ते कः? उभयोः भावम् उन्नीय यः सन्देशं दत्तवान्, यं प्रति प्रेषणीयमस्ति, द्वयोः अपि उभयोः भावम् उन्नीय स्वयमेव उत्तरं ददाति। कार्यं च सुश्लिष्टं कुरुते, स तु निसृष्टार्थः इति स्मृतः। येन प्रेषितः यत्समीपे प्रेषितः इति उभयोः। भावम्, अभिप्रायम् उन्नीय नाम स्वयमेव ज्ञात्वा, तैः अनुक्तमपि स्वयमेव ज्ञात्वा, ऊहित्वा स्वयमेव उत्तरं वदति, स्वयमेव प्रतिवाक्यं वदति। कदाचित् स्वस्य स्वामिनः सन्देशम् अन्यं प्रति प्रापयितव्यं भवति। तदा अनिरीक्षिततया तेन यं प्रति प्रापितं, तेन यः कोऽपि प्रश्नः अनिरीक्षिततया पृच्छते, तदा पुनः स्वामिनं पृष्ट्वा वदिष्यामि इति उच्यते चेत् दूतस्य असामर्थ्यं तत्र व्यज्यते। अतः सः तथा न करोति, स्वयमेव सन्दर्भोचितम् उत्तरं ददाति। सः निसृष्टार्थः इति उच्यते। तेन सह किं करोति? कार्यं सुश्लिष्टं कुरुते, सुसंगतं करोति। कार्यहानिः यथा न स्यात् तथा कार्यं साधयति। सः तादृशः दूतः निसृष्टार्थः। निसृष्टः इत्यस्य स्वबुद्धिस्वभावेन निष्पादितः इत्यर्थः। बुद्धिमान् भवति अयं। तेन तादृशः अर्थः नाम स्वाभिप्रायः, सः निसृष्टार्थः इति उच्यते। अयम् उत्तमः भवति महाबुद्धिसत्त्वात्, सुश्लिष्टकार्यकारित्वाच्च उत्तमः इति उच्यते। शिशुपालवध महाकाव्ये शिशुपालेन श्रीकृष्णान्तिकं प्रेषितः दूतः निसृष्टार्थः दूतः।
एवमेव दूत्यामपि निसृष्टार्थः भवति, दूती अपि भवितुमर्हति। मालती माधवे लवङ्गिका तादृशी भवति। वृत्तं विवृणोति उभयोरिति येन प्रेषितः यदन्तिके प्रेषितश्च इति स्पष्टीकरणं वर्तते। मितार्थं द्वितीयं, मितार्थभाषी कार्यस्य सिद्धिकारी मितार्थकः, यावद् भाषितसन्देशहारः सन्देशहारकः, द्वयोरपि लक्षणमत्र दत्तम्। मितार्थभाषी कार्यस्य सिद्धिकारी मितार्थकः, यावद् भाषितसन्देशहारः सन्देशहारकः इति भवति। मितार्थभाषी अयम् अल्पभाषी भवति, बहु न वदति, मितं परिमितम् अभिप्रायमेव भाषते। अथ च कार्यस्य स्वनियोगस्य सिद्धिकारी साफल्यकारी, साफल्यं सम्पादयति कारी, सः मितार्थकः दूतः। एषः स्वबुद्ध्या एव स्वस्य अभिप्रायं न प्रस्तौति, स्वामिना यदुक्तं तावदेव भाषते। मितार्थकः स्वाभिप्रायं तत्र प्रकटयितुं न गच्छति, परन्तु कार्यस्य साफल्यं साधयति। अयं मध्यमः भवति। निसृष्टार्थवत् बुद्धिमत्ता अस्य न भवति इति हेतोः, परन्तु सिद्धिकारित्वात् मध्यमः, अधमः न भवति। किरातार्जुनीये महाकाव्ये वनेचरः, पुनः शाकुन्तले अभिज्ञानशाकुन्तले मेनकया प्रहिता मिश्रकेशी, एवं भवता मध्यमरूपेण। तत्र किरातार्जुनीये तु सः वदत्येव वनेचरः, अतिशयितं किमपि न वदिष्यामि इति तत्र अभिप्रायं सः प्रकटयति, यत् वर्तते तदेव वदिष्यामि। पुनः सन्देशहारकः, यावद्भाषितसन्देशहारः सन्देशहारकः भवति। यावद्भाषितसन्देशहारः प्रेरकेण नाम स्वामिना यावद्भाषितं यदुक्तं तत्सन्देशं नाम वाचिकं सन्देशं हरति, नयति, सः सन्देशहारकः दूतः। मालती माधवे नन्दनप्रेषितः पुरुषः एतादृशः भवति। एवमेव दूती अपि भवितुमर्हति। मालविकाग्निमित्रे इरावती समीपे धारिण्या या प्रेषिता नागरिका, सा एतादृशी सन्देशहारिका दूती भवति। इतः परं सात्विकनायकस्य गुणाः शोभा विलासो माधुर्यं गाम्भीर्यं धैर्यतेजसी ललितौदार्यमित्यष्टौ सत्वजाः पौरुषा गुणाः। सत्वजाः इत्युक्ते सात्विकाः इत्यर्थः, सत्वगुणात् भवन्ति इति हेतुः। दूतनिरूपणानन्तरं सात्विक नायकगुणान् निरूपयति। तत्र शोभा विलासः माधुर्यं गाम्भीर्यं धैर्यं तेजः ललितम् औदार्यम् इति अष्टौ सत्वजाः पौरुषाः गुणाः भवन्ति। शोभा विलासः माधुर्यं गाम्भीर्यं धैर्यं तेजः ललितम् औदार्यम् इति अष्टौ सत्वजाः नाम सत्वगुणोद्भूताः। पौरुषाः इत्युक्ते पुरुषसम्बद्धाः नाम नायकमात्रगताः गुणाः। स्तम्भादयोपि भवन्ति सत्वजा एव, स्तम्भस्वेदोत्तरोमाञ्चः इत्यादि उक्तं खलु, तथापि ते स्त्रीपुरुष उभयसम्भवाः भवन्ति। स्तम्भस्वेदोत्तरोमाञ्चः स्वरभेदोत्तवेपतुः इत्यादि यदस्ति ते स्त्रीपुरुषसाधारणाः उभयसम्भवाः, परन्तु शोभादयः केवलपुरुष सम्भाव्याः इति एते पौरुषाः भवन्ति। तत्र शोभा इत्यस्य निरूपणं करोति। शूरता दक्षता सत्यं महोत्साहो अनुरागिता नीचे घृणादिके स्पर्धा यतः शोभेति तामुविदुः। शूरता दक्षता सत्यं महोत्साहः
नीचे घृणा, अनुरागिता, अधिके स्पर्धा ताम शोभाम विदुः। शूरता नाम वीरत्वं, दक्षता स्वकार्येषु नैपुण्यं, सत्यं नाम सत्यव्यवहारः, मिथ्यादिभाषणहीनता, महोत्साहः गुरुतर उद्यमः नाम महत्कार्येषु अपि प्रवृत्तिः। नीचे नाम अधमे घृणा जुगुप्सा, नीचे नाम स्वापेक्षया दुर्बले इत्यपि भवति, घृणा इत्युक्ते दया इत्यपि भवति। स्वस्मादपि ये कनिष्ठाः भवन्ति तेषु दया, किन्तु नीचाः नाम अधमाः ये भवन्ति तेषु जुगुप्सा, एतद्वयमपि अत्र सङ्गच्छते। अनुरागिता, लोके स्नेहवत्वम्, अनुरागः नाम प्रेम, स्नेहवत्वम्। अधिके नाम स्वस्यापेक्षया यः अधिकः भवति, अधिकबलवान् भवति, तत्र स्पर्धा, जिगीषा, जेतुमिच्छा। यतः प्रवर्तन्ते तां तादृशगुणप्रवर्तिनीं शोभां विदुः। शोभा इति वदन्ति, जानन्ति, भावयन्ति। तत्रापि अनुरागिता, शूरता, दक्षता, सत्यं, महोत्साहो अनुरागिता इति अस्ति खलु, तस्य एकम् उदाहरणं दर्शयति। अहमेव मतो महीपतेरिति सर्वः प्रकृतिष्वचिन्तयत्, उदधेरिव निम्नगा शतेषु अभवन्नास्य विमानना क्वचित् इति भवति। एतत्तु रघुवंशे वर्तते इदं पद्यम्। अजनीतिवर्णनपरं पद्यं भवति तस्मिन् प्रकरणे। प्रकृतिषु सर्वः महीपतेः अहम् एव मतः इति अचिन्तयत्, निम्नगाशतेषु उदधेः इव क्वचित् अस्य विमानना नाभवत् इति। प्रकृतिषु नाम प्रकृतयः नाम प्रजाः, तासु प्रजासु सर्वः निखिलः जनः महीपतेः राज्ञः अहम् एव हि मतः, अहमेव अभिमतः इति इत्थम् अचिन्तयत्, चिन्तितवान्। निम्नगा शतेषु, निम्नगा नाम नदी, निम्नं गच्छति इति। नदीसहस्रेषु उदधेः समुद्रस्य इव, समुद्रस्य यथा भवति तथैव अस्य राज्ञः क्वचित् कुत्रचिदपि विमानना नाम अनादरः, अपमाननं नाभवत्। अत्र सर्वेषु समत्वेन आदरवर्णनं वर्तते। अजस्य अनुरागिता प्रदर्शिता, तेन अनुरागिता इत्यस्य एतदुदाहरणं भवति। एवमेव अग्रे विलासः, माधुर्यं, गाम्भीर्यम् इत्यादीनामपि वर्णनं वर्तते। अग्रिमे पाठे तत् वयं पश्यामः। धन्यवादाः सर्वेभ्यः।